रेखा पूर्वः सहस्राक्षः सहस्रपातः शभोमिगुंसर्वतिर्वातशतसाङ्गुलं पुरुष एवेत गुंसर्वञ्जतभूतं च भाव्यं उतामृतविशेषानो जदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पूरुखः पादोऽस्वा भूतानि त्रिपादस्यामृतं देवी त्रिपादोर्ध्वा उदयत्पूरुखः पादोषेः भवत् पुनः ततो विखवन्विकरामत्सासनान शनेऽभि ततो विराड जायत विराजो अधिपूरुखः स जातो अद्यरिष्यत पश्चात् भूमिमथो पुरः तस्माद्गना सर्पहुतारि च शामानि जनिरे छन्दाग्मुषिजनिरे तस्माद् तस्माद्दशवा अजायन्त जे केचो भयादतः गावो हरिणे तस्माज्जाता अजावयः तञ्जतनं वारैकप्रोक्षन् पुरुखन् जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च जेजत्पुरुखं व्यदतो कतिधाभ्यकल्पयन् मुखं किमस्यासीत् किं बाहो किमोरोपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यः कृतः ऊरूतासिद्वैश्यः पृथिव्याङ्गो शूद्रो अजायत चन्द्रमा मनुषो जातस्य कछोः सूर्यो वजायत श्रोत्राद्वायुष्प्राणश्च मुखादग्निरजायत ॐ नाभ्या आश्रितन्तरिक्षकुंक्षिष्णोर्द्योः समवर्तता पृथिव्यां भूमृतिसः श्रोत्रात् तथा लोकान् कल्पयन् ॐ जत्पुरुषेण विखादेवादनाम तन्मतबसन्तोष्यासेदाजङ्ग्रेखमैदमः शरद्धभिः सप्तास्यासन् परिधः स्त्रीः सप्तसमिधाः कृताः देवाजिद्ग्नन्तन्माना अवदनन् पुरुखं पशुं मादनेनाद्रमयजन्त देवास्तानि धर्माणि देहनाकं महिमानः सचन्त तत्र पूर्वे साध्याः सन्ति देवाः इदं विष्णुर्विचक्रमे ते धानि दधे पदं मासमूढमस्य पागुंशुरे स्वाहा।